गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नः शृण्वन्नोतिभिः श्रीदसादनम् ॐ श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजे गर्वादिनीवती श्रीरामविद्यवतु महासरस्वती नमः। श्रीगुरुभ्यो नमः। हरि ओम्। वाजवस्थो वाजवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय ब्रह्मणः प्यायध्वग्निया देवपादमूर्जस्वतीः पयस्वतीः प्रजापतिरनमीवा यक्ष्मामावस्तेन ईशतमाघशतंसो रुद्रस्य हेतिः परिपूर्णत्तु ध्रुवा अस्मिन् गोपतौ स्यादभक्तिर्यजमानस्य पशून् पाहि यज्ञस्य दोषदसि प्रत्युष्टं रक्ष प्रत्युष्टा अराधयः प्रेमगाध्यशना बलिहिरच्छमनुना कृता स्वधया पितष्टात आवहन्ति कवचः पुरस्तात् देवेभ्यो दुष्टमिरबलिरासदे देवानां परिषूकमसि प्रशरवृद्धमसि देवबलिर्मा त्वान् ब्रह्मातिर्यः पर्वतेराध्यासमाच्छेत्ता ते मारुषं देवबलिः शतबलिशं विरोहसहस्रबलिशापि वयमुन्मृहेम पृथिव्याः सम्प्रजः पाहि सुसम्भृता त्वा सम्भरामि तीरास्नासीन्द्राण्ये सन्नहनं पूषादेः ग्रन्थिं ग्रथनातु सतेमास्थारिन्द्रस्य त्वा बाहुभ्यामुद्यच्छे बृहस्पतेर्मूर्ध्नाहराम्युर्वन्तरिक्षं वीरेवं गमवसि सुन्धध्वन्द्वैव्याय कर्मणे देवयज्ञायै मातरिश्वनो धर्मोऽसि द्यौरसि पृथिव्यसि विश्वतायासि परमेण ताम्ना ब्रह्मस्वमाह्वार्पसूनां पवित्रमसि शतधारं वसूनां पवित्रमसि सहस्रधारं हुतस्रोतो हुतोद्रत्सोऽग्नये बृहते नागाय स्वाहा द्यावा पृथिवीभ्यां सा विश्वायुस्सा विश्वव्यजाः सा विश्वकर्मा सम्प्रज्य ध्वमृतावरीरोर्मि मधुमत्तमा मन्द्राधनस्य सातये सोमेन त्वादलक्ष्मीन्द्राय दधि विष्णो हव्यकं रक्षस्व कर्मणे वान् देवेभ्यः शकेयं वेषाय त्वा प्रत्युष्टकं रक्षः प्रत्युष्टा अरातयो धूरसि धूर्वधूर्वन्तं धूर्प्रतयोस्मान् धूर्वदितं धूर्वयं वयं धूर्वामस्त्वं देवानामसि सस्तितमं पप्रितमं जुष्टतमं बन्धितमं देवहूतममहृतमसि हविर्धानन्द्रगं हस्वमाह्वामित्रस्य त्वा चक्षुषा प्रेक्षे माभेर्मा संविनिथा मा त्वाहिंसिषमुरुवाताय देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् निर्भवाम्यग्निशोमाभ्यामिदं देवानामिदमुनः सहस्रार्थे त्वा नारार्थे सुपरवीक्षेण वैश्वानरञ्जोदधृतं हन्तां वा पृथिव्योरुन्वन्तरिक्षमन्विहरित्यास्तोपस्थे साधयाम्यग्ने हव्यकं रक्षस्व देवो वत्सवितोत्पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिको देवीरग्रे भुवोऽग्रहिमं यज्ञन्नयदाग्रे यज्ञपतिं धत्तयुष्मानिन्द्रोह्रीगमित्रतूर्ये यूयमिन्द्रवर्णीध्वं रत्रतूर्ये प्रोक्षितास्थाग्नरे भोजुष्टं प्रोक्षाम्यग्निशोमाभ्यां शुन्धध्वन्देव्याय कर्मणे देवयज्ञाय अवधूतकं रक्षोऽवधूता योदित्यास्पृगसि प्रतित्वा पृथिवीवे त्वभिषमणमसिवानस्तप्लिं प्रतित्वादित्यास्पृग्वे अग्नेस्तनोरसि वाचो विसर्जनं देववीतये त्वा गृह्णाम्यत्रिरसि वानस्पत्यस्य इदं देवेभ्यो हव्यकं सुषमिषमिश्वेषमावदोर्जमावदद्युमद्वदभजगुं सङ्घातञ्जलेष्म वर्षवृद्धमसि प्रतित्वा वर्षवृद्धं वे त्वपराभूतर्गं रक्षः पराभूता भावो विवायुर्भो विविनक्तु देवो वत्सविता हिरण्यमाणमित्रति गृह्णातु अवधूतकं रक्षोऽवधूता अराजयोदित्यास्पृगसि प्रतित्वा पृथिवीवे दिवस्तं भनिरसि प्रतित्वादित्यास्पृग्वे धिषणासि पर्वत्या प्रतित्वा दिवस्तं भणिर्वे धिषणासि पार्वतीः प्रतित्वा पर्वतिर्वे देवस्य त्वा सवितुः प्रसवेश्विनोः बाहुभ्यां पूष्णो हस्ताभ्याम्
ऊष्णो हस्ताभ्यामधिपपामिधान्यमसिधिदेवान् प्राणायत्वा पानायत्वा व्यानायत्वा दीर्घामनुप्रसिद्धिमानुषेधान् देवो वस्वपिता हिरण्यपाणिः प्रतिगृह्णातु सृष्टिरसि ब्रह्म यच्छावाग्नेष्प्रव्यादे परिगम्बनिर्दग्धं रक्षो निर्दग्धा अरातयो ध्रुवमसि पृथिवीं दृगम्भायद्रगम्भ प्रजां दृगम्भ सजातानस्मै यजमानाय पर्योहसत्नमस्यन्तरिक्षं दृगम्भ प्राणं दृगम्भ पानं दृगम्भ सजातानस्मै यजमानाय पर्योहधरुणमसि दिवं दृगम्भ चक्षुर्दृगम्भ श्रोत्रं दृगम्भ सजातानस्मै यजमानाय पर्योहध दिशो दृगम्भ योनिं दृगम्भ प्रजां दृगम्भ सजातानस्मै यजमानाय पर्योहस्थ प्रजामस्मै रयिमस्मै सजातानस्मै यजमानाय पर्योहभृगोनामङ्गिरसान्तवसारप्यध्वैयानि घर्मे कपालानि प्रचिन्दन्ति वेसः ऊष्णस्तानि विप्रलगिन्दरवायो विमुञ्चताम् सम्भवामि समापो अग्निरग्मदसमोषयोसेन जगते घर्मधुमते विसृज्यध्वमध्यः परिप्रजाता सतमध्यविप्रज्यध्वञ्जनयति त्वा संयोम्यग्निरे त्वाग्निशोमाभ्यां मखस्य शिरोसि धर्मोऽसि विश्वायुरतस्वोरुते यज्ञपतिः प्रथतां तुचङ्गृह्णी श्वान्तरिता अराधनो देवस्त्वा सविता श्रवयतु परिशिष्ठे अधिनाग्निस्ते तनुममातिथागग्ने अभ्यगं रक्षस्व संब्रह्मणा वच्यस्वैकताय स्वाहा द्विराय स्वाहा त्रिताय स्वाहा आदरइन्द्रस्य बाहुरसि दक्षिणः सहस्रवृष्टिः शततेजा वायुरसि दिक्मतेजः पृथिवीदेव इन्द्रन्योषध्यास्ते मूलं माहिकं शिशमपहतोरः पृथिव्यै गच्छतो स्थानं वर्षते द्योर्वधानदेव सवितः परमस्याम्बरावतिशतेन वाशीयोऽस्मान् वेष्टिं च भजन् विष्णुस्तमतो वामोगपहतोरः पृथिव्या गजन्यै प्रजं गच्छतो स्थानं वर्षतु ते द्योर्वधानदेव सवितः परमस्याम्बरावतिशतेन वाशीयोऽस्मान् वेष्टिं च भजन् विष्णुस्तमतो मामोगरस्तेति ब्रह्मास्कारवसवस्त्वा परिगृह्णन्तु गायत्रेण छन्दसा रुद्रास्त्वा परिगृह्णन्तु त्रैष्टुभेन छन्दसा दित्यास्त्वा परिगृह्णन्तु जागतेन छन्दसा देवस्य सपितुः सवे कर्म गृह्णन्ति वेदसतमस्य तदनमश्रितः श्रीरसिधा असि स्वधा असुर्वीचासि वस्वीचासि पुरा क्रूरस्य विगर्भो निरक्षिन्नदाताय पृथिवीञ्जीरदानुजामैरजन् चन्द्रमसि स्थान् धीरासो अनुदृश्यजन्ते प्रत्युष्टकं रक्ष प्रत्युष्टा अरागजोऽग्नेर्वस्ते तिष्ठेन तेजसा निष्टपामि गोष्ठं मानं रक्षं वाजिनं त्वा सपत्नसाहकं सम्मार्जिमिवाचं प्राणं चक्षुश्रोत्रं प्रजान्यो निर्माणं रक्षं वाजिनीं त्वा सपत्नसाहीकुं सम्मार्जिमि आशासानासो मनसं प्रजाकं सौभाग्यं तनु अग्नेर्नवृता भूत्वा सन्नह्ये सुहृदायकम् प्रजस्वावयकं सुपत्नीरुपसेदिमा अग्ने सपत्नदम्भनमदब्धासो अपदाभ्यम् इमं विश्यामि वरुणस्य पाशय्यं पत्नीरसविता सुकेतः धातुश्चयो न सुकृतस्य लोकेस्योनं मे सह पत्या करोमि समाविशासं प्रजजा समग्ने पत्नसा पुनः सम्पत्नीपत्याहं गच्छे समात्मा तनुवा मम हीनां पयोस्योषधीनागुम्रसोतस्य ते क्षीयमानस्य निर्पपामि महीनां पयोस्योषधीना गुम्रसोदर्थेन त्वा चक्षुषा क्षेषु प्रजास्त्वा तेजोऽसि तेजो नुप्रे यज्ञस्ते तेजो माविगग्ने विक्वासि देवानां धाम्ने धाम्ने देवेभ्यो जुषे जुषे नमसि ज्योतिरसि तेजोऽसि देवो वस्वितोत्पुनाथच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शुक्लन्त्वा शुक्लायां धाम्ने धाम्ने देवेभ्यो जुषे जुषे गन्धाभिज्योतिस्त्वा ज्योतिषत्रिस्त्वात्रिषि धाम्ने धाम्ने देवेभ्यो जुषे जुषे गृह्णामि कृष्णोऽस्याखरेष्ठोऽग्निरे त्वा स्वाहा वेदिरसि बहिषे त्वा स्वाहा बहिरसि सृष्ट्यस्त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा स्वधा विदुर्भ्य ऊर्ध्वः परिषद्भ्य
ऊर्जा पृथिवीं गच्छत विष्णोस्तूपो स्यूर्णामृतसन्त्वा विश्वासस्थं देवेभ्यो गन्धर्वोऽसि विश्वस्मादीशतो यजमानस्य परिधिर्ड ईडित इन्द्रस्य बाहुरसि दक्षिणो यजमानस्य परिधिर्ड ईडितो मित्रावरुणो त्वोत्तरतः परिधत्तान् ध्रुवेण धर्मणा यजमानस्य परिधिर्ड ईडितः सूर्यस्वा पुरस्तात् पातुकस्याश्रितभिषस्याभीतिको क्रन्द्वागमेद्युमन्थनं समिधीमह्यग्ने मृहन्तमध्वरे विशो इन्द्रे स्थो वसूनागं रुद्राणामादित्यानागं सदसि सीतजुगोरवरुध्रुवासि कृताशीनाम्ना प्रियेण नाम्ना प्रिये सदसि सीदयिता असदंस्कृतस्य केता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपतिं पाहि मायजनियम् भुवनमसि विप्रथस्वाग्ने यष्टरिदं नमः युप्रेह्यग्निस्त्वाह्वयति देवयज्ञाय उपभृदेहि देवस्त्वा सविताह्वयति देवयज्ञाय अग्ना विष्णो मा वामवक्रमिषं विजिहासां मासन्ताक्तं लोकं मे लोककृतो वृणुतं विष्णो स्थानमसीत इन्द्रो अरुणोर्धीर्याणि समारभ्योर्ध्वो अध्वरोदि विस्पृशमः कृतो यज्ञो यज्ञपतेन्द्रान् स्वाहा पाहि माग्ने दुष्करिता सुचरिते भजमखस्य शिरोऽसि सञ्ज्योतिषा ज्योतिरङ्काम् वाजस्य मा प्रसवेनो ग्राभेणोदग्रवीत् अथा सपत्नाकुम् इन्द्रो मे निग्राभेणाधराकुन्मः ग्राभम् च निग्राभम् च ब्रह्मदेवा अविवृधन् अथा सपत्ना इन्द्राग्नि मे विशोचीनान् व्यस्यताम् वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वात्तकं विहानाभियन्तु वयः प्रजान्यो निर्माणं वृक्षमाप्याजन्तामापओषधयो मरुतां पृषदयस्थलिवं गच्छततो नो वृष्टिमेतजा आयुष्पाग्ने स्यायं मे पाहि चक्षुष्पा अग्ने चक्षुर्मे पाहि ध्रुवादियं परिधिं पर्यधत्था अग्ने देवपणिभिर्पीयमाणः तन्त एतमनुजोषं भरामिने देशत्वदपचेतजाति यज्ञस्य वातः उपसमितगुं सर्गः सावभागास्थेषा बृहन्तः प्रस्तरेष्ठा भगिषदश्च देवा इमां वाचं विश्वे गृणन्त आसद्यास्मिन् बलिषिमादयध्वमग्नेर्पामपन्नगृहस्य सदसि सापयामि सुम्नाय सुम्निनि सुम्ने माधत्तन्त्रुपादमग्ने लब्धायो शीततलनो पाहि माद्यदिवः पाहि प्रसिद्ध्यै पाहि दुरिष्ट्यै पाहि दुरग्नन्येन पाहि दुश्चरिता रविषन्नः पितङ्गृणसुषरायो निःस्वाहा देवा गातुविदो गातुं वित्त्वा गातुमिदमनसस्वत इमन्नो देवदेवेषु यज्ञज्ञः स्वाहा पाहि स्वाहा पादेधाः उभावामिन्द्राग्नी आहुवध्या उभाराधसः सहमादयध्यैः उभाधातारा विशाखं रहीनामुभावाजस्य सातजे हुवेवाम् अश्रपं विभूरिदावत्तरावां विजामातुरुतवाघाश्चालात् अथा सोमस्य प्रयति युवभ्यामिन्द्राग्निस्तोमञ्जलजामिलभ्यम् इन्द्राग्नेन पुरोदासपत्नेन सूनुतम् साकमेकेन कर्मणा शुचिन्नस्तोमन्नवजातमध्येन्द्राग्निवृत्रहनाजुषेथाः भाहि वातुं सुभवाजो हरिवितावाजगुं सद्य उशते श्रेष्ठाः वयमुद्वापथस्वतेऽर्थन्नवाजसादये धिये पूषन्न युज्महि अर्थस्पथः परिपतिं वचस्या कामेन कृतो अभ्यानकम् सनोरासच्छुरुदश्चन्द्राग्राथियन्ति यगुं श्रीशताति प्रपूषा क्षेत्रस्य पतिना वयगुं भिरेणे वययामसि रामश्वं मोषयित्वा सुनो मृडातीदृशे क्षेत्रस्य परे मधुमन्त्रमूर्व्यन्ध्येनुरिवपयो अस्मासु धुष्वा मधुश्रुतन्धृतमिवसुभूतमृतस्य नः पतयो मृडयन्तु अग्नेय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽध्यस्मज्जुहुरानमेनो भूयिष्ठां ते नमोक्तिं विधेम आदेवानामपि पन्थामगन्मयच्छक्नवामतदनुप्रवोढुम् अग्निर्विद्वान् सयात्सेदुहोतासो अध्वरान् च ऋतून् कल्पयाति यद्वाहिष्ठनन्दरग्नजे बृहदच्च विभावसो
महिषी भक्तद्वयस्तद्वाजा उदीरते अग्ने कुम्भारजानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयोः त्वमग्ने प्रतपा असि देवामग्नेश्वा वै यज्ञे श्रीड्यः यद्वो वयं रविनाम प्रतानि विदुषान् देवा अविदुष्टरासः अग्निष्टद्विश्वमा प्रणाति विद्वान् येभिर्देवागं ऋतुभिः कल्पयाति हरिः ओम् अनुराधा नक्षत्रे वृश्चिक राशि जातस्य कृत्तिका नक्षत्रे जातायाः श्वेता नाम्न्याः श्रीवत्सगोत्रस्य आश्लेषा नक्षत्रे कर्कटक राशि जातस्य ब्रह्मण्यब्रह्मणोऽस्त्रीरमाणस्य नक्षत्रे तुलाराशि जातायाः उदयलक्ष्मीनाम्न्याः नक्षत्रे अंधरागुजातस्य रामस्वामिधर्मणो श्रीधुमानस्य श्रवणनक्षत्रे मकरराशौ जातस्य नारायणस्वामिधर्मणो श्रीधुमानस्य श्रीधुमास आधुरगोत्रोद्भवस्य रोहिणीनक्षत्रे मकरराशुजातायाः अवयोः सह कुटुम्बयोः क्षेमस्थैर्यधीर्यवीर्यविदिध आयुरारोग्यैश्वर्यदानां धृतिप्रदाः आयुष्यं भोजासिकरन्तो भारतो नगरः सुखिनो भवन्तु मङ्गलानि सन्तु उत्तराभिवृद्धिः